नमस्ते प्रिय प्रेक्षक अत श्रीमद मेल्पत्तूर नारायण भट्टवादेन विरचितात् श्रीमन्नारायणीयात् क्षीरसागर मथनं कूर्मावतारम् इति 27तम अध्यायात् समुद्धृतः प्रथमः श्लोकः अहमत्र पठामि। दुर्वासाः सुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं का क्षान्तिः त्वदितरदेवतांशजानाम्। अथ श्लोकस्य पदच्छेदः। दुर्वासाः सुरवनिताप्तदिव्यमाल्यं शक्राय स्वयम् उपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं का क्षान्तिः त्वदितरदेवतांशजानाम्। अनन्तरम् अन्वयः। दुर्वासाः सुरवनिताप्तदिव्यमाल्यं स्वयं शक्राय उपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते सति शक्रं शशाप त्वदितरदेवतांशजानां का क्षान्तिः। अन्ते सारांशश्च। दुर्वासमहर्षिः देवस्त्रियः सम्मानरूपेण लब्धम् अतिविशिष्टं दिव्यहारं देवेन्द्राय अदात्। देवेन्द्रस्य गजेन ऐरावतेन माल्यमेतत् विदीर्णिते सति कोपिष्ठः दुर्वासः देवेन्द्रं शशाप च। भवतः हृदे इतरदेवांशभूजाताः क्षमाहीनाः भवन्ति इति श्लोकस्य सारांशः। धन्यवादः।